परमात्मने नमः। अथ प्रथमोऽध्यायः। अर्जुनविषादयोगः। युधामन्यश्च विक्रान्तौ उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथः। अस्माकं तु विशिष्टाय तानि भोजाद्विजोत्तमं नायका मम सैन्यस्य सञ्जातान् तान् प्रवीमिते। भवं भीष्मश्च कर्णश्च कृपश्चास्तमितिञ्जयः अश्वत्थामावृकर्णश्च सौमदत्तिश्च दैवता। अन्ये च भगवान् शूर मदर्थे जक्तजीविता नानाशस्त्रप्रहरण सर्वे युद्धविशारदा। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे देश बलं भीमाभिरक्षितम्।